प्रधानमंत्री नरेंद्र मोदी अद्य स्वच्छ भारत मिशन नगरम् इति अभियानान्तर्गतं द्वितीयस्य चरणस्य शुभारम्भं करिष्यति। नवदिल्ल्याः डॉक्टर अम्बेडकर इंटरनेशनल सेंटर इति केन्द्रे आयोजयिष्यते कार्यक्रमः। नगरीय क्षेत्रे जलप्रबन्धन परिष्काराय अमृत इति द्वितीयचरणस्यापि समारम्भः। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः आजादी का अमृत महोत्सव इत्येतस्याः श्रृंखलायाः अन्तर्गतम् अद्य उत्तरप्रदेशस्य प्रयागराजे स्वच्छ भारत अभियानस्य शुभारम्भं करिष्यति। सिंगल यूज प्लास्टिक इत्येतस्य अपशिष्टस्य निस्तारणाय जागरूकता अस्ति अस्य एकमासं यावत् प्रवर्तमानस्य अभियानस्य उद्देश्यः। पर्वकालम् आलक्ष्य केन्द्रीय स्वास्थ्य मंत्रालयेन कोरोना विषये जनान् संचेतितवान्। उक्तं यत् महामारीम् अवलम्ब्य असावधानतां नैव समाचरन्तु देशवासिनः। देशस्य 48 जनपदेषु इदानीमपि संक्रमणप्रतिशतता 5.10 अस्ति। तत्रैव देशे साम्प्रतं यावत् प्रायः 89 कोटि जनेभ्यः सूच्यौषधं दत्तम्। दुबई एक्सपो इति वाणिज्य मेलकस्य शुभारम्भः जातः। मेलके जगतः प्रायः 92 देशाः सहभागं कुर्वन्तः सन्ति। भारतम् अत्र बृहत्तमसहभागित्वेन भविष्यति। केन्द्रीय मन्त्री पीयूष गोयलः एक्सपो 2020 मेलके भारतीय हट्टकानाम् अद्य उद्घाटनं करिष्यति। अथ क्रीडावार्तासु। IPL स्पर्धायां चेन्नई सुपर किंग्स दलं प्ले ऑफ इत्येतस्मिन् चरणे प्रविष्टवत्। गतरात्रौ सनराइजर्स हैदराबाद दलं 6 क्रीडकैः पराभूतं। महेन्द्र सिंह धोनी 6 धावनाङ्कान् रचयित्वा दलं विजयी कृतवान्। अभिवादये, अहमस्मि ऋचा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य नवदिल्ल्यां नागरीयं स्वच्छ भारताभियानं कायाकल्पं नागर परिवर्तनाय च अटलाभियानम् अमृतम् इत्यस्य द्वितीयचरणस्य शुभारम्भं करिष्यति। प्रधानमन्त्रिणः दृष्टिकोणानुरूपं स्वच्छ भारताभियानम् अथ च अमृतम् इत्येतत् नगरेषु अवकरमुक्तवातावरणं निर्मातुं जलसंरक्षणस्य लक्ष्यं च अधिगन्तुं सुसज्जतमस्ति। केन्द्रप्रशासनस्य महत्वाकांक्षी-अभियानद्वयम् इदं नगराणां समाह्वानानि सम्मुखीकर्तुं प्रभावीरूपेण उन्मूलनदिशि महत्वपूर्णः पदक्षेपः अनुमीयते। अपि च 30-200 वर्षं यावत् सततविकासलक्ष्यानि अधिगन्तुं साहाय्यकरं भविष्यति। अवसरे अस्मिन् केन्द्रीय नागर आवास प्रकरणानां मन्त्री हरदीप सिंह पुरीः अथ च राज्यानां केन्द्रशासितप्रदेशानां च नागर विकास मन्त्रिणः उपस्थिताः भविष्यन्ति। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः आजादी का अमृत महोत्सव इत्येतस्याः श्रृंखलायाः अन्तर्गतम् अद्य उत्तरप्रदेशस्य प्रयागराजे स्वच्छ भारत अभियानस्य शुभारम्भं करिष्यति। सिंगल यूज प्लास्टिक इत्येतस्य अपशिष्टस्य निस्तारणाय जागरूकता इति अस्ति एकमासं यावत् प्रवर्तमानस्य एतस्य अभियानस्य उद्देश्यः। केन्द्रीय मंत्री अनुराग सिंह ठाकुरः प्रयागराजस्य मोतीलाल नेहरू राष्ट्रीय प्रौद्योगिकी संस्थानस्य प्रांगणे आयोक्ष्यमाणे कार्यक्रमे अभियानस्य अस्य शुभारम्भं करिष्यति। प्रधानमंत्री नरेंद्र मोदी ह्यः दृश्य श्रव्य माध्यमेन राजस्थानस्य जयपुरे पेट्रो रसायन प्रौद्योगिक संस्थानस्य उद्घाटनं कृतवान्। सममेव 4 नूतन चिकित्सकीय महाविद्यालयानां शिलान्यासम् अपि कृतवान्। अस्य कार्यक्रमस्य अन्तर्गतं प्रधानमंत्री मोदी उक्तवान् यत् कोविड महामार्याः काले जनानां कल्याणाय अथ स्वास्थ्य क्षेत्रे राष्ट्रम् आत्मनिर्भरं कर्तुम् अस्माभिः संकल्पः कृतः। देश के स्वास्थ्य सेक्टर को ट्रांसफॉर्म करने के लिए हमने एक राष्ट्रीय अप्रोच, एक नई राष्ट्रीय स्वास्थ्य नीति पर काम किया। स्वच्छ भारत अभियान से लेकर आयुष्मान भारत और अब आयुष्मान भारत डिजिटल मिशन तक ऐसे अनेक प्रयास इसी का हिस्सा है।
भारत ऑस्ट्रेलिया इति देशद्वयेन अग्रिमं वर्षान्तं यावत् व्यापक आर्थिक व्यापारे सम्बद्धे सन्धिपत्रे हस्ताक्षराय सहमतिः प्रकटिता। वाणिज्य मंत्री पीयूष गोयलः गुरुवासरे ऑस्ट्रेलियायाः वाणिज्य मन्त्रिणं डैन तेहान इत्यमुं मिलितवान्। उभयोः मध्ये सञ्जातं द्विपक्षीय वार्तानन्तरं पक्षद्वयेन सहमतिः प्रकटिता यत् प्रवर्तमानं वर्षान्तं यावत् कतिपयेषु सरल सन्धिपत्रेषु शीघ्रमेव हस्ताक्षरं करिष्यते। अवधेयं यत् भारत ऑस्ट्रेलिया देशम् अन्तरा व्यापक व्यापारिक सन्धि विषये प्रातः गत एकदशकवर्षतः वार्ता प्रचलति। अस्मिन् सन्धिपत्रे वस्तूनाम् अथ सेवानां समेषां विषयाः सम्मिलिताः भवेयुः, तदर्थं प्रयासः अस्ति। An option that has been given under the GATS framework, where once the intention for a full-fledged FTA or a comprehensive economic partnership is declared and announced and agreed upon formally, they do allow an interim agreement to cover areas of immediate interest. You could call them the low-hanging fruits, where both sides have a very positive interest in expanding trade between the two sides, which could be kick-started or which could be implemented in the interim, while the contours of the final agreement may take a little longer period of time. पर्वकालम् आलक्ष्य केन्द्रीय स्वास्थ्य मन्त्रालयेन कोरोना विषये जनान् सञ्चेतितवान् अस्ति। तेनोक्तं यत् महामारीम् अवलम्ब्य देशवासिनः असावधानतां नैव समाचरन्तु। देशस्य 48 जनपदेषु इदानीमपि संक्रमणप्रतिशतता 5.0 अस्ति। तत्रैव राष्ट्रव्यापी सूच्यौषधप्रयोगाभियानस्य अन्तर्गतं साम्प्रतं यावत् देशे प्रायः 89 कोटि जनेभ्यः सूच्यौषधं दत्तं। डेंगू रोगस्य निराकरणाय अपि पदक्रमाः उत्थाप्यन्ते। देशे कोरोना सूच्यौषध प्रयोगाभियानं सफलतापूर्वकं प्रवर्तमानमस्ति। राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानस्य अन्तर्गतं साम्प्रतं यावत् प्रायः 89 कोटि सूच्यौषध मात्राः प्रदत्ताः। एतस्य सूच्यौषध प्रयोगाभियानस्य 57,200 दिनम् अर्थात् गतं बुधवासरं यावत् 59 लक्षतः अपि अधिकेभ्यः लाभार्थिभ्यः सूच्यौषधं वितरितम्। शीर्ष न्यायालयेन गुरुवासरे केन्द्र प्रशासनम् अनुमतं यत् कतिपय कृषक संघटनानि विरुद्ध्य वादश्रवणार्थं याचिकायाः पञ्जीकरणं कर्तुं शक्यते। ध्येयं यत् कृषकाः आन्दोलनाय मार्गावरोधं कुर्वन्तः सन्ति इत्येतस्य विरोधे केन्द्रेण शीर्ष न्यायालये याचिका पञ्जीकृता आसीत्। अत्र विषये वादश्रवणकाले उच्चतम न्यायालयेन उक्तं यत् केन्द्रं कृषक संघटनानां विरोधे याचिकां पञ्जीकर्तुं शक्नोति। शीर्ष न्यायालयेन स्पष्टीकृतं यत् यदि संसदि वादश्रवणेन अथ न्यायिक मञ्चैः समस्यायाः समाधानं शक्यते तर्हि मार्गावरोधः कथं कृतः अस्ति। शीर्ष न्यायालयेन कथितं यत् अस्मिन् विषये याचिका पञ्जीकरणस्य अनन्तरं वादश्रवणं सोमवासरे भविष्यति। ऐषमः दुबई एक्सपो इति वाणिज्य मेलकस्य शुभारम्भः जातः। एतस्मिन् मेलके जगतः प्रायः 92 देशाः सहभागं कुर्वन्तः सन्ति। भारतम् अत्र बृहत्तम सहभागित्वेन भविष्यति। केन्द्रीय मंत्री पीयूष गोयलः एक्सपो 2020 इत्यस्मिन् मेलके इंडिया पवेलियन इति भारतीय हट्टकानाम् अद्य उद्घाटनं करिष्यति। कोविड महामार्याः अनन्तरं जगति $5 ट्रिलियन मुद्रायाः अर्थव्यवस्थात्वेन अग्रे सरतः गतिशील भारतस्य यात्रायाः प्रदर्शनं भविष्यति। यद्धि एकः प्रौद्योगिकः चमत्कारः अस्ति, अत्र न केवलं जीवन्त भारतीय संस्कृतिः, एतस्य इतिहासः प्रत्युत क्षमताः अवसराः चापि प्रदर्शयिष्यन्ते।
इंडियन प्रीमियर लीग इति स्पर्धा मालिकायां ह्यः क्रीडिते एकस्मिन् द्वन्द्वे चेन्नई सुपर किंग्स इत्येतत् दलं सनराइजर्स हैदराबाद इत्येतत् दलं 6 क्रीडकानां सुरक्षापूर्वकं पराजयत्। सनराइजर्स हैदराबाद दलेन निर्धारितेषु 20 क्षेपचक्रेषु 7 क्रीडकानां हानिपुरस्सरं ऊनचत्वारिंशदधिकैकशतं धावनाङ्काः अर्जिताः। अपरतः चेन्नई सुपर किंग्स इत्येतत् दलं क्रीडकचतुष्टयस्य हानौ लक्ष्यमिदं प्राप्तवत्। चेन्नई सुपर किंग्स दलं शृङ्खलायां शीर्षस्थानं भजते। अद्य कोलकाता नाइट राइडर्स इत्येतत् दलं पंजाब किंग्स दलं सम्मुखीकरिष्यति। ऑस्ट्रेलिया भारतयोः महिला क्रिकेट दलयोर्मध्ये ह्यः ब्रिस्बेन क्रीडाङ्गणे पाटलवर्णीयेन कन्दुकेन सह प्रथमा अहोरात्र्या निकषस्पर्धा समारब्धा। भारतेन स्वीये प्रथम पर्याये क्रीडकस्य एकस्य हानिपुरस्सरं 32 धावनाङ्काः समधिगताः। भारतीयपक्षतः स्मृति मन्दाना भव्यप्रदर्शनपूर्वकं 80 धावनाङ्कान् समधिगतवती। अवधेयास्पदमस्ति यत् भारतीय महिला दलेन ऑस्ट्रेलियां विरुध्य निकषस्पर्धा अस्य शताब्दस्य 6 वर्षे क्रीडिता आसीत्। उभे दले 15 वर्षानन्तरं निकषस्पर्धायां परस्परं सम्मुखीकुरुतः। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।